नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः चतुष्षष्टितमश्लोकः अहमत्र पठामि। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। अथ श्लोकस्य पदच्छेदः। रागद्वेषवियुक्तैः तु विषयान् इन्द्रियैः चरन् आत्मवश्यैः विधेयात्मा प्रसादम् अधिगच्छति। अथ श्लोकस्य अन्वयः। विधेयात्मा रागद्वेषवियुक्तैः आत्मवश्यैः इन्द्रियैः विषयान् चरन् तु प्रसादम् अधिगच्छति। अथ श्लोकस्य सारांशश्च। जितमानसः रागद्वेषरहितानि स्वाधीनानि इन्द्रियाणि विषयसुखानि अनुभूय शान्तिमवाप्नोति। बाह्यविषयाः न तेभ्यः विधेयात्मनः रागद्वेषाः एव मनसः मालिन्यहेतवः इति भगवान् कृष्णः अर्जुनं प्रति अस्मिन् श्लोके उपदिशति। धन्यवादः।